ॐ अथ वास्तुसूक्तम्। श्रीगुरुभ्यो नमः। हरिः ॐ। वास्त अष्पते ध्रुवास्थूणागुं सत्रगुं सौम्यानां द्रप्सो भेत्ता पुरागुं शश्वती नामिन्द्रो मुनीनागुं सखा गृह्यं भयं यच्चेद्विपात्सु यदुचेच्चतुष्पात्सु भयं यदस्ति अग्निर्यविष्ठ्यः प्रणुदतु तद्भयगुं शन्नः प्रजाभ्यः शमुनः पशुभ्यः अक्षस्पन्देऽङ्गचले च यद्भयं यद्वाशिते यदुचेद्दुरुक्ते अग्निर्यविष्ठ्यः प्रणुदतु तद्भयगुं शन्नः प्रजाभ्यः शमुनः पशुभ्यः दुःस्वप्ने पापस्वप्ने च यद्भयग् स्वप्नाशने यदमेध्यदर्शने अग्निर्यविष्ठ्यः प्रणुदतु तद्भयगुं शन्नः प्रजाभ्यः शमुनः पशुभ्यः वास्त अष्पते प्रतरणो न एधिगयस्फानो गोभिरश्वेभिरिन्दो अजरासस्ते सख्ये स्यामपि ते पुत्रान् प्रतिनो जुषस्व अमीबः वास्तो अष्पते विश्वारूपाण्या विशन् सखा सुषेव एधिनः वास्त अष्पते प्रतिजानीह्यस्मान् स्वावेशो अनमीवो भवानः यत्त्वे महे प्रतितन्नो जुषस्व शन्न एधि द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। वास्तोष्पते नमस्तेऽस्तु भूषय्या निरतः प्रभो मद्गृहे धनधान्यादिसमृद्धिं कुरु सर्वदा। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।